उदय पुरुषः पादो शेह भवात् पुनः ततो विश्वं यत्रामतो शासनानसने अपि तस्मात् विराड जायत विराजो अधिपुरुषः स जातो अच्चरिष्यत पश्चात् भूमिमतो पुरः यत्पुरुषेण हविषा देव यज्ञमतन्वत वसन्तो अस्या सीदाज्यम् इष्म शरत्कविः सप्तास्य संपरिदयः त्रिसप्तः समिदः कृताः देवातन्यज्ञं सन्मानाः अबद्धं पुरुषं पशुं तं यज्ञं बर्हिषि प्रोक्षन् पुरुषं जातमग्रतः तेन देवा अयजन्त साध्या ऋषयश्चये तस्मात् यज्ञः सर्वभूतः संभृतं वृषधाज्यं पशुगुष्ठगुश्चक्रे वायव्यान् आरण्यान् ग्राम्याश्चये तस्मात् यज्ञः सर्वभूतः सामानि जग्निरे चन्दागुंसि जग्निरे तस्मात् यजुस्तस्मात् अजायत तस्मात् अस्वा अजायत एकेतो भयातः गावो जग्निरे तस्मात् यत्पुरुषं सददुः कदिधा व्यकल्पयन् मुखङ्किमस्य कौ बाहु का ऊरु पादावुच्येते ब्राह्मणो अशमुखमासीत् बाहु राजेन्द्रकृतः ऊरु तदस्य अध्वैष्यः पद्भ्यागुं शूद्रो अजायत चन्द्रमा मनसो जातः चक्षो सूर्यो अजायत मुखादिन्द्रस्नाष्टिश्च प्राणात् वायुरजायत आभ्य आसीदन्तरिक्षं शीर्ष्णौद्यौ समवर्तत पद्भ्याम्बो विद्दशस्मोत्रात् तदा लोकाघुम् अकल्पयत् वेदाहमेतं पुरुषं महात्तमो आदिश्यवत्रं तपसस्तु पारे सर्वाणि रूपाणि विचित्य धीरः नामानि कृत्वा विधन्यदास्ते दाता पुरस्थाज्य मुदाजहार सक्रः प्रविद्वान् प्रदितस्रतस्रः तमेवं विद्यानम्रः इह भवति नान्यः पन्था विद्यते यनाय यज्ञेन यज्ञमैदन्त देवाः तानि धर्माणि प्रथमान्यनासन्न देहनाकं महिमान सञ्चन्त यत्र पूर्वे साज्या सन्ति देवाः अद्य सम्भूतः पृथिव्ये रसाः च विश्वकर्मण समवर्तदादि तस्य त्वष्टा विदधध्रुपमेति तत्पुरुषस्य विश्वमाजानमग्रे वेदाहमेदं पुरुषं महान्तमो आदित्यवर्णं तपसः परास्तात् तमेवं विद्यानम्रः इह भवति नान्यः पन्था विद्यते यनाय प्रजापतिश्चरति गर्भे अन्तः अजायमानो बहुधा विजायते तस्य धीराः परिजानन्ति योनिं मरीचीनां पदमिच्छन्ति वेदसः यो देवेभ्यो आतपति यो देवानां पुरोहितः पूर्वे यो देवेभ्यो जातः नमो रुचाय ब्रह्मये रुचं ब्राह्मं जनयन्तः देवा अग्रे तदब्रुवन् यद्वैव्यं ब्राह्मणो विद्यात् तस्य देवा असन्वसे श्रीष्ठते लक्ष्मीश्च पत्नौ अहोरात्रे पार्श्वे नक्षत्राणि रूपम् अश्विनौ व्याज्यम् इष्टं मनिषाणां आमुं मनिषाणां सर्वं मनिषाणां ॐ धच्छयो आवृणीमहे गातुं यज्ञाय खातुं यज्ञपतये दैवीके स्वस्तिरस्तु नः स्वस्तिर्मानुषेभ्यः ऊर्ध्वं जगातु भेषजन् शन्नो अस्तु द्विपदे शञ्चतुष्पदे ॐ शान्ति शान्ति शान्तिः What's it?